इयमाकाशवाणी देहली संस्कृतसौरभम् इत्येतस्मिन् कार्यक्रमे अद्यतनीया वार्ता श्रूयताम्। विषयः अस्ति विभिन्नरूपेषु संस्कृतस्य महत्त्वम् इति। वार्ताकारः अस्ति देहलीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य माननीयः कुलपतिः आचार्यो मुरली मनोहर पाठकः। मान्याः, संस्कृतं न केवलं भारतस्य अपितु समग्रस्यापि विश्वस्य प्राचीनतमा भाषा अस्ति इत्यत्र नास्ति सन्देहलेशावसरः। भारते तु अस्याः भाषायाः महत्त्वं सर्वातिशायि वर्तते। भारतीयासु प्रायशः सर्वासु भाषासु संस्कृतशब्दानां प्राचुर्यं दरीदृश्यते। अत एव संस्कृतं भारतस्य प्रतिष्ठयोः अन्यतमं मन्यते। तदेव उक्तमस्ति, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति। संस्कृतभाषायाः वाङ्मयम् अत्यन्तं व्यापकम् अस्ति। ज्ञानात्मके सोपाने चिन्तनधारायां च समग्रस्य विश्वस्य विद्वत्समाजे संस्कृतवाङ्मयम् समादृतम् अस्ति। वैदिकवाङ्मयस्य अध्येतारः, अन्वेष्टारः, तत्त्ववेत्तारश्च संस्कृतभाषायाम् उपलब्धं गरिमाणं गूढत्वं च अङ्गीचक्रुः। विगतेभ्यः बहुवर्षेभ्यः संस्कृतभाषायाः साहित्यस्य च शिक्षणप्रशिक्षणयोः क्षेत्रं विभुत्वेन अग्रे सरति। भारताद् बहिः विदेशिनः अध्येतारः संस्कृतमधीत्य संस्कृते एव अनुसन्धानं कुर्वन्ति। संस्कृतभाषायाः ज्ञाननिधिना सह परिचयं वाञ्छन्ति। संस्कृतस्य सम्भाषणकलां च ते शिक्षन्ते। संस्कृतव्याकरणस्य वारिधौ स्नातुमिच्छन्ति। विगतेभ्यः 5 दशकेभ्यः आकाशवाणी संस्कृतभाषायां समाचारं प्रसारयति। दूरदर्शनकेन्द्रमपि विगतेभ्यो बहुवर्षेभ्यः संस्कृते समाचारं प्रसार्य विभिन्नान् नाट्यमञ्चन काव्यपाठेत्यादीन् कार्यक्रमान् आयोजयति। चलच्चित्रक्षेत्रेऽपि आदिशङ्कराचार्यस्य जीवनम् आधृत्य आदिशङ्कराचार्य इत्यभिधेयं चलच्चित्रं निर्मितमासीत्। साहित्यिकपत्रकारितायाः सोपाने बह्व्यः शोधपत्रिकाः देशे विदेशेषु च प्रकाश्यन्ते। इदानीम् अस्माकं देशे तादृश्यः प्रतिष्ठिताः साहित्यिक्यः पत्रिकाः सन्ति याः समकालीनस्य साहित्यस्य प्रतिनिधित्वं कुर्वते। संस्कृतस्य प्रकाशनक्षेत्रम् अत्यन्तं व्यापकम् अस्ति। अतिस्थूले सोपाने संस्कृतवाङ्मयस्य अनुवादः साङ्ग्लं भारतीयभाषासु वैदेशिकभाषासु च सम्पादितः सम्पाद्यमानश्चास्ति। संस्कृतस्य पाण्डुलिपीः आधृत्य व्यापकं शोधकार्यम् इदानीं विश्वे प्रचलति। विगतेभ्यः बहुवर्षेभ्यः नासायाम् अनुसन्धानकेन्द्रे संस्कृतस्य कक्षाः प्रचलन्ति। विदेशेष्वपि जर्मनी, थाईलैंड, अमेरिका प्रभृतिषु देशेषु नैरन्तर्येण संस्कृते अनुसन्धानं प्रचलति। किञ्च वर्तमानसमये प्रत्येकं क्षेत्रेषु संस्कृतस्य महत्त्वम् अन्यूनं वर्तते एव। तत्रापि आधुनिकपरिवर्तमानसमाजस्य विविधक्षेत्रेषु संस्कृतमाध्यमेन नैकविधं कार्यं सम्पादयितुं शक्यते। अत एव न केवलं संस्कृतिसंरक्षणाय एव अपितु विज्ञानक्षेत्रे, अनुसन्धानक्षेत्रे, पत्रकारिताक्षेत्रे एवं अन्येषु बहुविधेषु क्षेत्रेषु संस्कृतभाषायाः नितान्तम् आवश्यकता सर्वैः अनुभूयते प्रतीयते च। अंतरिक्षप्रबन्धन संस्था नासा इत्यनयापि संस्कृतभाषा संगणकस्य कृते अत्यन्तम् उपयोगिनी इति अङ्गीकृतम् अस्ति। राष्ट्रियशिक्षानीतौ 2020 इति आख्यायां संस्कृतस्य संरक्षणाय संवर्धनाय च विशिष्टं प्रावधानं विहितं वर्तते। उदाहरण
उदाहरणरूपेण अहम् इदं प्रस्तौमि। संस्कृते मातृशब्दः व्यवह्रियते, तस्यैव शब्दस्य हिन्द्यां माता, आङ्ग्लभाषायां मदर, बङ्गलायां माता, लेटिन् इत्याख्यभाषायां मातेर् इति भवति। एवमेव पितृशब्दस्य हिन्द्यां पिता, आङ्ग्लभाषायां फादर, बङ्गलाभाषायां पिता, लेटिन् भाषायां च पातेर् भवति। तथा च भाषान्तराणां शब्दाः स्वीयं वाच्यार्थं परित्यज्य अर्थान्तरेषु शक्ताः भवन्ति। यथा राजीनामा इति अयं शब्दः पूर्वोत्तरदेशेषु समन्वयः इत्यर्थे प्रयुक्तो भवति, परन्तु महाराष्ट्रे, नेपालदेशे च त्यागपत्रम् इत्यर्थे प्रयुक्तो भवति। अतएव मीमांसाशास्त्रे आर्यम्लेच्छाधिकरणे आर्योक्तीनामेव प्रामाण्यं स्वीक्रियते, परन्तु संस्कृतभाषायाः शब्दरूपाणां धातुरूपाणां च एकरूपता सर्वत्र संरक्षणीया भवति। अतएव अस्यां भाषायां देशज भाषाणां प्रभावः नैव अवलोक्यते। अतएव प्रसंगेऽस्मिन् नैषधाख्य ग्रन्थस्य अयं श्लोकः इदं तथ्यं पुष्णाति। अन्योन्य भाषा नवबोध भीतेः संस्कृतिमाभिर्व्यवहारवत्सु दिग्भ्यः समेतेषु नरेषु वाग्भिः सौवर्ग वर्गो न जनैर्चिह्नि इति। अर्थात परस्परं भाषा नवबोध भयात् जनाः संस्कृतम् एव वदन्ति। संस्कृतस्य देव मनुष्य साधारणत्वात् एते देवाः एते मनुष्याः इति तत्रत्यैर्न ज्ञाता इति भावः। अतः इयं देवभाषा इति रूपेणापि कथ्यते। देवभाषा इत्यनेन देवानां भाषा देवभाषा इति अभिप्रायः न भवति, अपितु देवभाषा इत्यनेन देवाय भाषा देवभाषा इति तादर्शे चतुर्थी अवगन्तव्या। अर्थात यः कोऽपि जनः एनां भाषां वदति सः स्वयमेव देवः भवति इत्ययम् अर्थः ज्ञायते। अत्र भाषायां बृहत्तराणाम् अर्थानां कथनम् एकेनैव वाक्येन कर्तुं शक्यते। अतएव प्रत्ययमालायाः अत्र विधानं वर्तते। यथा प्रियमाख्यातुमाचक्षाणां प्रेरयितुं वा इच्छति इति त्रिष्वर्थेषु पिप्रापयिषति इति एकम् एव पदं प्रयुक्तं भवति। अन्य भाषासु इदं सौविध्यं न लभ्यते। अस्यां भाषायां संकेत माध्यमेन गूढार्थाः अपि निहिताः भवन्ति। यथा देवानां प्रियः इति कथनेन मूर्खः अर्थः ज्ञातो भवति। एवमेव यदि देवप्रियः इति अस्य शब्दस्य प्रयोगो भवति तर्हि एतस्य अर्थः सज्जनः इति भवति। तथैव समाजः इत्यनेन मनुष्याणां संघः अवगम्यते, समजः इत्यनेन पशूनां संघः इति अर्थः अवबुध्यते। अस्यां भाषायां सुविपुलं साहित्यं निबद्धं वर्तते, यस्य प्रभावः सर्वत्र आधुनिके जगति अस्त्येव। यथा आयुर्वेदे, राजनीतौ, अर्थशास्त्रे, विज्ञानक्षेत्रे अन्यत्र सर्वत्रापि अस्य प्रभावः द्रष्टुं शक्यते, दृश्यते च। गुरुत्व संकर्षण विषये महर्षि पतंजलेः अनेके सिद्धान्ताः आधुनिकैः समादृताः सन्ति। तदेव महाभाष्यम् अवलोकनीयं भवति। यथा अचेतनेष्वपि लोष्टः क्षिप्तो बाहुवेगं गत्वा नैव तिर्यक् गच्छति, नोर्ध्वमारोहति, पृथ्वी विकारः पृथ्वीमेव गच्छत्यान्तर्यतः। यथा या एता आन्तरिक्ष्यः सूक्ष्माः आपः तासां विकारो धूमः, सः धूमः आकाशे निवाते नैव तिर्यक् गच्छति, नार्वागवरोहति, अब्धिकारो अपः एव गच्छत्यान्तर्यतः। तथा ज्योतिषो विकारो अर्चिः आकाशदेशे निवाते सुप्रज्वलितं नैव तिर्यक् गच्छति, नार्वागवरोहति, ज्योतिषो विकारो ज्योतिरेव गच्छतान्तर्यतः इति। एवं प्रकारेण सर्वत्रापि लोकव्यवहारस्य उपयुक्ताः विषयाः प्रतिपादिताः वर्तन्ते। तेषां ज्ञानाय अवश्यमेव सर्वैरेव संस्कृतं पठनीयम्। अतएव अन्ते अहं वदामि श्रीमद्भारत गौरवंश विपुलं ज्ञानप्रभाभासुरं सर्वे सन्तु निरामया इति वचः संपोषकं पावनं। देवानामपि दैवतं धनमिहा मुत्रार्थ संपत्प्रदं तद्वै संस्कृतमद्य सर्वमनुजैः संरक्षणीयं मुदा। अथ च गोपायितायामिह देववाण्या स्याद्रक्षणं भारतवासिनां हि अतोऽत्र कर्तव्यधियामराणां संरक्षणीया मृतभारती श्रीः संरक्षणीया मृतभारती श्रीः इति शम्।
इयमद्य वार्तासीत् विभिन्नरूपेषु संस्कृतस्य महत्त्वम् इति। अनेनैव कार्यक्रमोऽयं सम्पन्नतामेति।